निरूपकता गमयन् शमयन्नरलोकरुजं विजयी भवयादगिरीशविभो जनताभिमतार्पणशीलपते भवभीतसमुद्धरणैकमते याद गिरीश ृसिंह श्रीन श्रीन भजे श्रीनृसिंहं भजे श्रीनृसिंहं भजे यादशैलेशलीश न मे ज्ञानमात्यन्तिको भक्तिभाव न मे साधुचर्यात्वमेवासि सर्वम् इतीवापि विश्वास त्वदीय त्वदीयोऽप्यहं सर्वमेवं त्वदीयम् त्वदीये समस्ते मदीयत्वभावाच्चिरात् संहृतात् मोहितो नाथसत्यम् इदानीं तु लक्ष्मी ससेवाविशेषात् निरस्तं हि मे मोहजातं समस्त जानतामयानाध जन्म कृतानि सर्वपानि क्षन्तव्यानि दयामया नरसिंह रमेशकृपा जलधे सुरवैरिहिरण्यवितार

అమ్మవారికి లక్ష కుంకుమార్చన జరుగుతుంది విష్ణ పుణ్యాహి కార్యక్రమాలు జరిగిన తర్వాత స్వామివారికి అలంకార మండపానికి వేంచేసినారు త్రివేంద్రపతిగా స్వామివారి స్వామివారు దర్శనం దర్శనమిస్తారు సాయంకాలం వృత్తి గ్రహణ అంకురార్పణ జరుగుతాయి స్వామివారి పరవాసుదేవుడిగా గరుడు వాహనంలో భక్తులకు దర్శనమిస్తారు ఈ రోజు యొక్క విశేషమిది సేవించండి తరించండి స్వస్తి

भव यादगिरीश विभो पितास्रीन् नृसिंह विभुश्री नृसिंह गतिश्रीन् ीनृसिंह नृसिंहं भजे यादशैलीशलीश न मे ज्ञानमात्यन्तिको भक्तिभाव न मे साधुचर्यात्वमेवासि सर्वम् इतीवापि विश्वास ऐष त्वदीय त्वदीयोऽप्यहं सर्व नीं तु लक्ष्मी सेवाविशेषात् निरस्तं हि मे मोहजातं समस्त अजानतामयानाथ जन्मकोटिशतैरपि कृतानि सर्वपानि क्षन्तव्यानि दयामया कृपा जलधे सुरवैरिहिरण्यवितारणतः नरलोकहितार्दरतत् सततं विजयी भव यादगिरीशविभो